वीरः हनुमान् सीतापरित्यागवृत्तान्तः। रामेण सह आगताः सर्वे अञ्जनादेव्या कृतेन विविधेन सत्कारेण नितरां सन्तुष्टाः। तद्विषये एव वार्तालापं कुर्वन्तः ते अयोध्यां प्रत्यागतवन्तः। मार्गे सीता यशोधराम् उक्तवती, मया पूर्वम् एव उक्तम् आसीत् खलु, भवत्याः पत्युः कोऽपि अपायः न भविष्यति इति। हनुमन्तं शरणं गतः ययातिः इष्टार्थं साधितवान् इति। तदा यशोधरा सीतां कृतज्ञतापूर्वकं पश्यन्ती, अम्बा, भवत्याः श्रीरामस्य च अनुग्रहस्य कारणतः एव एतत् सिद्धम्। हनुमतः हृदये प्रभुना श्रीरामेण सह स्थिता भवती दृष्टा अस्माभिः। अपूर्वं दृश्यं तत्। तस्य दर्शनात् वयं कृतार्थाः जाताः इति उक्तवती। आञ्जनेयस्य हृदये श्रीरामेण सह स्थिता सीता देवी अस्माभिः अपि दृष्टा इति वदन्तौ चन्द्राङ्गदः चन्द्रमुखी च महता सन्तोषेण उत्साहेन च करताडनं कृतवन्तौ। तूष्णीं तिष्ठताम् इति यशोधरा तौ नेत्रसङ्केतेन सूचितवती। बालयोः व्यवहारं सकुतूहलं प्रीत्या पश्यन्तीं सीताम् उक्तवती सा, आर्ये सीतादेवी, भवत्याः मुखे मातृच्छाया स्फुटं दृश्यते। अचिरात् एव भवती पुत्रवती भविष्यति इति भासते इति। सीता लज्जाम् अनुभवन्ती मन्दहासपूर्वकं यशोधरां दृष्ट्वा, भवती वयसा मम अपेक्षया कनिष्ठा चेदपि उभौ रत्नतुल्यौ पुत्रौ प्राप्य ज्येष्ठत्वं सम्पादितवती। भवत्याः वचनम् आशीर्वादं भावयामि इति उक्तवती। शिबिकायाम् उपविष्टे ते उभे अपि एवं वार्तालापं कृतवत्यौ अयोध्यां प्राप्तवत्यौ। ययातिः सपरिवारं तिष्ठन् कानिचन दिनानि रामस्य आतिथ्यं प्राप्तवान्। सीता यशोधरया सह वार्तालापं कुर्वती तस्याः पुत्राभ्यां सह जल्पनक्रीडाहासादिभिः सन्तोषेण दिनानि यापयति स्म। तौ तु बालौ सीताम् अम्ब अम्ब इति सम्बोधयन्तौ तां परितः एव विहरन्तः स्म। अतः सीता आनन्दसागरे निमग्ना इव। ततः केषाञ्चिद्दिनानाम् अनन्तरं ययातिः रामस्य अनुज्ञां प्राप्य पत्न्या पुत्राभ्यां च सह स्वराज्यं प्रति गतवान्। कस्याचित् पूर्णिमारात्रौ सीता रामेण सह अन्तःपुरस्य उद्याने विहरन्ती आसीत्। यदा चन्द्रोदयः जातः तदा रामः, सीते तत्र पश्यतु तावत् इति सीताम् उद्दिश्य उक्तवान्। तदा सीता पूर्वानामिकायां कौसल्यायां रामचन्द्रः उदयं प्राप्नुवन् अस्ति इति उक्तवती। न तथा, सीतादेव्याम् एतादृशः एव अपूर्वं कश्चन चन्द्रोदयः भविष्यति इति पूर्वां दिक् सन्दिशन्ती अस्ति इति उक्तवान् रामः। स च चन्द्रः रामचन्द्रसदृशः इव भविष्यति इत्यपि वदन्ती अस्ति सा इति उक्तवती सीता। तावदेव न, सीतादेव्याः सदृशम् अपि तस्य जनिष्यमाणस्य चन्द्रस्य भविष्यति इत्यपि वदन्ती अस्ति सा इति मन्दहासपूर्वकम् उक्तवान् रामः। उभौ अपि सन्तोषेण हसितवन्तौ। तौ यत्र स्थितवन्तौ आस्तां ततः अनतिदूरे लघुसरोवरे कुमुदद्वयं विकसत् आसीत्। सरोवरस्य सौन्दर्यस्य आस्वादनं कुर्वती सीता किञ्चित्कालं मौनं स्थितवती। ततः उत्थाय रामेण सह अन्तःपुरं गतवती। रात्रेः प्रथमः यामः यदा अतीतः तदा उत्थाय आगता सीता चन्द्रशालायाम् उपविश्य उद्यानसौन्दर्यं
निर्निमेषं दृष्टवती। सरोवरजले प्रतिफलिताः चन्द्रकिरणाः उद्यानशोभां वर्धितवन्तः आसन्। चन्द्रकिरणैः स्नातं कुमुदद्वयं तु नक्षत्रम् इव विराजमानं नेत्रानन्दकरम् आसीत्। गन्धमादनपर्वते वसन् हनूमान् जपं तपः च कुर्वन् दिनानि यापयति स्म। एतेन क्रमेण कति वर्षाणि यापितानि इत्येव न ज्ञातं हनूमता। कदाचित् रामस्य परमाप्तः वयोवृद्धः भद्रः अयोध्यातः आगत्य हनूमन्तम् उक्तवान्, भवता अविलम्बेन आगन्तव्यम् इति प्रभुः श्रीरामः सूचितवान् अस्ति इति। भद्रस्य मुखं म्लानम् आसीत्। महती चिन्ता मुखे स्फुटं दृश्यते स्म। भद्र, किं प्रवृत्तम्? अयोध्यायां कः विशेषः? कापि अहितकरी घटना प्रवृत्ता वा तत्र? इति पृष्टवान् हनूमान्। तदा भद्रः सुदीर्घं निश्वस्य अयोध्यायां बहु प्रवृत्तम् इति उक्तवान्। भद्र, यत् प्रवृत्तं तत् मङ्गलकरम् उत अमङ्गलकरं सर्वं वदतु तावत् इति उक्तवान् हनूमान्। अस्तु, सङ्ग्रहणे प्रवृत्तं निवेदयिष्यामि इति उक्त्वा भद्रः अयोध्यायाः घटनायाः विवरणं कृतवान्। कदाचित् कश्चन ब्राह्मणगणः ऋषिभिः सह रामसमीपम् आगच्छत्। अवदच्च, शम्बूकः नाम कश्चन तपः कर्तुम् अनर्हः वेदाध्ययनं कृत्वा तपसि निरतः अस्ति। अतः धर्महानिः जाता। तस्य परिणामतः अस्माकं ग्रामस्य कश्चन बालकः अकालमरणं प्राप्तवान्। अतः भवता अविलम्बेन शम्बूकस्य वधः करणीयः इति। प्रजाहितं चरमं लक्ष्यं मन्यमानः रामः स्वदेशे बालकस्य अकालमरणम् असहमानः अरण्यं गतवान्। अधोमुखं स्थित्वा कठोरे तपसि लीनस्य शम्बूकस्य वधं कृतवान् च। एतद् दृष्ट्वा तदीया पत्नी कपिला रामम् उद्दिश्य, राजन्, भवता अचिरात् एव विपत् सम्मुखीक्रियत। इदानीं यद् दारुणं कृत्यं कृतं तस्य फलं तत् इति उक्त्वा प्राणत्यागं कृतवती। एतदनन्तरं कदाचित् रामः मया सह रात्रौ नगरप्रदक्षिणं कुर्वन् आसीत्। तदा नगरसीमायां रजकस्य कस्यचित् गृहे विवादः प्रचलन् आसीत्। कुत्रापि गत्वा कानिचन दिनानि स्थित्वा प्रत्यागतां पत्नीं रजकः सम्यक् ताडितवान्। तस्यै गृहं प्रवेष्टुम् अनुमतिं न दत्तवान् च। तदा व्रणितशरीरा सा महिला उच्चैः रोदनं कुर्वती 14 वर्षाणि लङ्कायां स्थितया सीतया सह रामः सन्तोषेण जीवति। एवं स्थिते किं भवान् रामापेक्षया श्रेष्ठः येन मां निराकुर्यात् इति कोपेन पतिं पृष्टवती। तदा सः पानमत्तः रजकः क्रोधेन ज्वलन्, राजा अहं यथा इच्छा तथा व्यवहरामि इति चिन्तयित्वा रामः परपुरुषवशे स्थितां सीतां पुनः प्रतिगृहीतवान्। किन्तु अहं रामः इव बुद्धिविहीनः न खलु इति सर्वेषां पुरतः उक्तवान्। एतत् रामः अपि श्रुतवान्। नितरां खिन्नः सः लक्ष्मणम् आहूय आज्ञापितवान् यत् सीताम् अरण्ये परित्यज्य आगच्छतु इति। गर्भिणी सीता पूर्वदिने रामम् उक्तवती आसीत् यत् ऋष्याश्रमाः मुनिपत्न्याः च द्रष्टव्या इति मम इच्छा इति। अग्रजस्य श्रीरामस्य आज्ञां पालयन् लक्ष्मणः ऋष्याश्रमप्रदर्शनव्याजेन सीतां रथे उपवेश्य अरण्यं नीत्वा तत्र रामस्य आज्ञां श्रावयित्वा तां तत्र परित्यज्य प्रत्यागतवान्। सीतावियोगतप्ताय रामाय आहारादिकम् अपि न अरोचत। दिने दिने सः कृशः जातः। एतद् द्रष्टुं न शक्तवान् अहम्। रामं बाल्यात् अपि अहं पश्यन् अस्मि खलु।
चन्द्रः आवश्यकः इति यदा बाल्ये रामः रोदनं कृतवान् आसीत् तदा अहं दर्पणम् आनीय चन्द्रबिम्बं प्रदर्शितवान् आसम्। रामः यदा दर्पणे दृष्टवान् तदा तदीयं मुखम् अपि तत्र दृष्टम्। तदा रामः एतद् दृष्ट्वा रामचन्द्रः इति उक्तवान् आसीत्। यदा अहं स्वमुखं तस्य मुखस्य समीपे नीत्वा हसन् इदानीम् इति पृष्टवान् तदा रामः रामभद्रः इति उक्तवान् आसीत्। एतादृशः मम प्रियः रामः रजकस्य कारणतः कष्टं प्राप्तवान् इति स्मरतः मम तस्मिन् रजके महान् क्रोधः आगतः। सः रजकः मारणीयः इति आलोच्य अहं रजकवसतिं गत्वा सः रजकः कुत्र इति विचारितवान्। रामविषये अतिलघुवचनम् उक्तवन्तं तं कठोरं दण्डयितुम् इच्छन्तः वयम् एव अन्विष्टवन्तः। किन्तु सः रजकः एतं विषयं कथमपि ज्ञात्वा इतः पलायितवान् अस्ति। तस्य पत्नी अपि न दृश्यते इति उक्तवन्तः तद्ग्रामीणाः जनाः। लक्ष्मणेन अरण्ये परित्यक्ता सीता नदीप्रवाहे पतनार्थं प्रयत्नं कृतवती। तावता तत्र आगतः वाल्मीकिमुनिः तां तस्मात् प्रयत्नात् निवारयन् आश्रमं नीतवान्। वाल्मीकेः आश्रमे सीता यमलौ प्रसूतवती। तयोः बालयोः नाम लवः कुशः चेति निश्चितम्। यदा तौ बालकौ ग्रहणसमर्थौ जातौ तदा वाल्मीकिः तयोः विद्याभ्यासम् आरब्धवान्। आत्मना रचितं रामायणं तौ बोधितवान्। तौ तत् काव्यं रमणीयतया गातुं समर्थौ जातौ। सीता तौ युद्धविद्यां बोधितवती। कदाचित् लवकुशौ अयोध्याधिपतिः श्रीरामः कथम् अस्ति, तस्य पत्नी सीतामाता कथं स्यात् इति द्रष्टव्यम् इति आलोच्य रामकथां सुमधुरं गायन्तौ अयोध्यां प्रति गतवन्तौ। रघुवंशस्य पूर्वजाः अश्वमेधयागं कृतवन्तः आसन्। तादृशे महायागे प्रवर्तितः चेत् श्रीरामः सीतावियोगदुःखं किञ्चित् वा विस्मर्तुं शक्नुयात् इति आलोच्य आचार्यवसिष्ठादयः रामं बोधितवन्तः यत् अश्वमेधयागः आचरणीयः इति। सुवर्णमयं सीताविग्रहं स्वपार्श्वे स्थापयित्वा श्रीरामः अश्वमेधयागे उद्युक्तः अभवत्। तस्मिन् एव दिने रामकथां गायन्तौ लवकुशौ अयोध्यानगरं प्रविष्टवन्तौ। मार्गे एतौ दृष्ट्वा एतयोः मुखात् रामकथां च श्रुत्वा सन्तुष्टः लक्ष्मणः तौ राजप्रासादं प्रति नीतवान्। राजप्रासादे लवकुशौ रामकथागानम् आरब्धवन्तौ। सीतायाः अग्निप्रवेशसन्दर्भं तौ प्रत्यक्षं दृष्टम् इव वर्णितवन्तौ। तच्छ्रुत्वा कौसल्या अन्तःपुरस्त्रियः यागकारयितारः ज्येष्ठाः परिवारजनाः पुरप्रमुखाः लक्ष्मणादयः च अश्रूणि स्रावयन्तः सीतायाः विग्रहं दृष्ट्वा दीर्घं निश्वसितवन्तः। तौ मुनिबालकौ मन्यमानः रामः स्वसमीपम् आहूय प्रीत्या आलिङ्ग्य विविधैः उपायनैः सत्कृत्य प्रेषितवान्। यागविधिः समाप्तः। अन्ते रघुवंशस्य सूर्यध्वजेन अलङ्कृतः यागाश्वः स्वेच्छाविहारार्थं प्रेषितः। स च यागाश्वः सर्वत्र सञ्चरन् वाल्मीकेः आश्रमस्य समीपम् अगच्छत्। अश्वस्य ललाटे यत् फलकम् आसीत् तत् पठित्वा एषः रामस्य यागाश्वः इति ज्ञात्वा स्ववीरतान्यनताम् अङ्गीकर्तुम् अशक्नुवन्तौ लवकुशौ यागाश्वं बद्धवन्तौ। यागाश्वस्य रक्षणार्थं गताः भरतः शत्रुघ्नः लक्ष्मणः च लवकुशाभ्यां सह युद्धं कुर्वन्तः मूर्छां गतवन्तः।
अन्ते रामः एव स्वयं युद्धार्थं गतवान्। यदि आवयोः माता निष्कलङ्का पतिव्रता च स्यात् तर्हि आवयोः बाणौ शत्रुनाशनं कुर्याताम् इति प्रतिज्ञां कृत्वा बाणं प्रयुक्तवन्तौ लवः कुशः च। तयोः बाणयोः स्पर्शात् रामः मूर्छां गतः सन् अधः पतितवान्। तत्र आगता सीता रामस्य पादौ स्पृशन्ती तं सचेतनं कृतवती। वाल्मीकिः प्रवृत्तं सर्वं निवेद्य परमपवित्रतां सीताम् अयोध्यां नयतु इति रामम् आदिष्टवान्। यदि सीता शपथपूर्वकं स्वपातित्र्यं प्रमाणीकृत्य प्रजाः अङ्गीकारयेत् तर्हि अहं तां परिगृह्णीयाम् इति उक्तवान् रामः। अयोध्यां गता सीता पुत्रौ रामाधीनं कृत्वा मम पवित्रस्य साक्षिणी एषा भूदेवी मां परिगृह्णातु इति उक्तवती। तत्क्षणे भूमिः कम्पिता जाता, दिशः अन्धकारमयः जातः, विद्युत् स्फुरिता, मेघाः गर्जितवन्तः। किम् एतत् प्रवर्तते इति ज्ञातुम् इच्छन्तः अयोध्यजनाः धावन्तः तत् स्थलम् आगतवन्तः यत्र सीता आसीत्। मणिमये सिंहासने उपविष्टा भूदेवी उपरि आगता। तत् सिंहासनं नागकन्यकाः ऊढवत्यः आसन्। भूदेवी सिंहासनात् अवतीर्य माता शिशुं यथा तथा सीतां हस्ताभ्याम् उन्नीय सिंहासने उपविश्य सीताम् अङ्के उपवेशितवती। भूमिः पुनः कम्पमाना जाता। सीता सहिता भूदेवी अदृश्यतां गतवती। सर्वेषु आश्चर्येण पश्यत्सु एषा अपूर्वा घटना घटिता आसीत्। समग्र अयोध्या कम्पिता जाता चेदपि एकम् अपि वस्तु स्वस्थानात् च्युतं न आसीत्। सीतायाः अदृश्यतां दृष्ट्वा नितरां क्रुद्धः रामः भूमेः छेदार्थं धनुषि बाणं योजितवान्। तदा अशरीरवाणी श्रुता। राम रघुवंशस्य सर्वे राजानः भूमिं मातृसमानां भावयन्तः तां पूजितवन्तः पोषितवन्तः च। किं भवान् भूमेः विदारणं करोति? स्वयं कृतस्य अपराधस्य निमित्तं भूमेः दण्डनं किमर्थम्? सीतया प्रतिज्ञा भवता एव कारिता खलु? अनन्यगतिका सीता मातरं शरणं गतवती। पुत्रवत्सला माता तां नीतवती। इदानीं किं क्रोधेन शोकेन वा कृतस्य फलम् अनुभोक्तव्यं तावदेव इति। एतत् श्रुत्वा हतप्रभः रामः धनुः अधः स्थापितवान्। रामः लवकुशौ युवराजौ कृत्वा स्वयं च विषादमूर्तिः संस्थितवान्। अश्वमेधयागस्य अश्वः उत्तरदिक्तः पूर्वस्यां दिशि गच्छन् अस्ति। लक्ष्मणः भरतः शत्रुघ्नः च सैन्येन सह तम् अनुसरन्तः सन्ति इति स्वकथां समापितवान् भद्रः। शिलाप्रतिमा इव उपविश्य अश्रूणि स्रावयन् सर्वं श्रुतवान् हनूमान् अश्रूणि मार्जयित्वा उत्थाय अहम् एतत्क्षणे एव रामसमीपं गमिष्यामि। भवान् यथानुकूल्यं मन्दम् आगच्छतु इति भद्रम् उक्त्वा गदाम् उन्नीय स्कन्धे आरोप्य आकाशमार्गम् आश्रित्य अयोध्यां प्रति निर्गतवान्। अनुवर्तते।